ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं वैशाखमासे शुक्लपक्षे नवम्यां भौमवासरे एतदनुसारं मई मासस्य 6 दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणं कृत्वा अस्माभिः विवेकचूडामणिरिति ग्रन्थस्य आश्रयः विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः ध्यानवासनाप्रकरणे निरूपयन्ति यत् अस्माकं शरीरं जलवत् एतस्मिन् शरीरे स्थितः आत्मा चंदनवत् यह संघर्षणेन घर्षणेन ज्ञानेन ध्यानेन साधनया उपासनया आराधनया सेवया भक्त्या समर्पणेन च सुगन्धितः भवति वा सुगन्धितः अस्ति तत्प्रतीयते। काचिद् क्रिया भवति चेद् क्रियायाः फलं भवति। शास्त्रेषु उक्तमस्ति यदस्माकम् आत्मा सुवासितः अस्ति सुगन्धितः अस्ति। अस्माकम् आभ्यन्तरजगति अपि एका सुरभिः वर्तते यस्याः सुगन्धः उत्कृष्टः अस्ति। सुवासः सुशोभनं वस्त्रं भवति चेदपि सुवासः, एवं च सुष्ठु सुचारु गन्धः अस्ति चेदपि सुवासः। तर्हि एतस्य सुगन्धस्य अनुभवः भवति, अनुभूतिर्भवति
ज्ञानेन ध्यानेन साधनया वा विविधाः उपायाः दर्शिताः सन्ति, किन्तु अस्माकम् आभ्यन्तरजगति परमात्मना एकः सुगन्धः स्थापितः वर्तते। भगवतः शङ्करस्य यदा उपासना भवति तदानीमपि तत्र अस्माभिः मन्त्रे श्रूयते सुगन्धिं पुष्टिवर्धनम्। तर्हि येन सुगन्धेन अत्र बहु सम्यक् प्रकारेण पोषणं भवति। सुगन्धेन पोषणम्, आम् सुगन्धेन पोषणम्। घ्राणस्य आहारः अस्ति सुगन्धः। यदि मनुष्यः जिह्वया किमपि न खादति, यदि मनुष्यः नेत्राभ्यां किमपि न पश्यति, यदि मनुष्यः कर्णाभ्यां किमपि न शृणोति चेदपि मनुष्यः घ्राणेन भुक्त्वा स्थातुं शक्नोति। परमात्मना इति कृत्वा मुखात् उपरि नासिका प्रदत्ता। यदा अस्माभिः भोजनं क्रियते चेत् आदौ भोजनं सर्वादौ नेत्रे पश्यतः यदिदं भोजनम् उचितमस्ति वा अनुचितमस्ति। नेत्रे कथयतः भोजनम् उचितमस्ति, तथापि नासिका तस्य परीक्षणं करोति इति कृत्वा सर्वादौ ग्रासः भोजनम् अस्माकं नासिकायाः अग्रभागे अस्माभिः स्थाप्यते। यदा सुगन्धस्य अनुभवः भवति, उचितः आहारः अस्ति इति निर्णयः भवति, पश्चात् नेत्रनासिकाभ्यां यदा अनुमतिः सम्प्राप्यते तदानीं तद्भोजनं मुखं प्रविशति, पश्चात् चर्वणा भवति, पश्चात् तद्भोजनम् अस्माभिः भुक्तमस्ति इति वक्तुं शक्यते। किन्तु अत्र तिस्रः वासनाः सन्ति। ताभ्यः वासनाभ्यः यदा मुक्तिर्भवति तदानीं मनुष्यस्य शरीरात् एकः उत्तमः सुगन्धः वायुः प्रवहति, सुगन्धस्य अनुभवः भवति। शास्त्रेषु बहुवारम् इदं प्रोक्तं वर्तते, बहुषु स्थानेषु इदं प्रोक्तमस्ति। यदा मनुष्यस्य अन्तःकरणं शनैः शनैः पूर्णतया शुद्धं भवति तदानीं तस्मात् मनुष्यात् सुगन्धः आगच्छति, नान्यथा सुगन्धः न आगच्छति। परमात्मना स्थापितं वर्तते सर्वत्र, हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम्। तर्हि अत्र सुगन्धः सर्वेषु शरीरेषु वर्तते इति कृत्वा सर्वेषामपि शरीराणां सुगन्धः भिन्नः भिन्नः भवति। किन्तु यदा काचित् प्रक्रिया भवति, यदा मलिनम् अन्तःकरणं शुद्धं भवति, यदा समर्पणभावः आगच्छति, यदा ज्ञानं विकसितं भवति तदा तस्य सुगन्धस्य अनुभवः भवति। अस्माभिस्तु केवलं शरीरस्य सुगन्धविषये चर्चा क्रियते। श्रीमद्भागवत महापुराणे तु मलात् अपि सुगन्धः आयाति इति पंचमस्कन्धे ऋषभदेवस्य चरिते इदम् आगच्छति। यत् शरीरे सुगन्धः अस्ति इति न, शौचक्रियया अपि विविधासु दिक्षु ऋषभस्य यत् सौरभं वर्तते, सुरभि वर्तते, सुगन्धः अस्ति। तर्हि शरीरात् यत्किमपि निर्गच्छति वा शरीरे यत्किमपि अस्ति तस्मात् सुगन्धस्य अनुभूतिः तदा भवति यदा मनुष्यः ज्ञानसम्पन्नः भवति। अयं मनुष्यः ज्ञानी अस्ति, एतस्य मनुष्यस्य अन्तःकरणं शुद्धमस्ति, तत् कदा कथं ज्ञातुं शक्यते? तर्हि अत्र भगवत्पादे कदाचित् स एव उपायः दर्शितः वर्तते, यत्र उक्तमस्ति यदा तिसृभ्यः वासनाभ्यः मनुष्यः यदा मुक्तः भवति तदानीं चन्दनसदृशी सुरभि, चन्दनसदृशः सुगन्धः तस्य शरीरस्य शोभावृद्धिं करोति। अर्थात् तादृशः सुगन्धः तत्र भवति। अस्माकं शरीरेपि
चन्दनस्यापि विविधप्रकाराः सन्ति। चन्दनम् एकविधं नास्ति, दशविधं चन्दनं वर्तते। चन्दनस्य 10 प्रकाराः शास्त्रेषु निर्दिष्टाः सन्ति। 10 प्रकारेषु यत्किमपि चन्दनं तत्र सुगन्धरूपेण तस्मात् शरीरात् आगच्छति। अस्माभिः अनुभूतं वर्तते। केचन महानुभावाः महापुरुषाः सन्तचरणाः तादृशाः सन्ति ये कदापि फेनिलेन स्नानं न कुर्वन्ति, तथापि तेषां शरीरात् सुगन्धः एव आगच्छति। अहमत्रावसरे पूज्यपादानां श्रीकृष्णशङ्करशास्त्रिणां पूज्यदादाजी चरणानां स्मरणं करोमि। अस्माभिः सह एकः विशिष्टः कालः अनुभूतः वर्तते। पूज्यचरणैः पूज्यपादैः दादाजी चरणैः कदापि फेनिलेन, फेनिलः अर्थात् साबु सोप्, तेन स्नानं न कृतं, तथापि यदा यदा अस्माभिः तेषां सन्निधिः सम्प्राप्यते, नैकट्यं सामीप्यं सम्प्राप्यते, तदा तदा तेषां शरीरात् उत्तमः सुगन्धः अस्माभिः अनुभूतः वर्तते, उत्तमा सुरभिः अस्माभिः अनुभूता वर्तते। तर्हि अयम् एकः अनुभूतेः विषयः वर्तते। कः पुरुषः, कः जनः कीदृशः वर्तते, कस्य शरीरं कीदृशमस्ति, तद् घ्राणेन ज्ञातुं शक्यते, नासिकया ज्ञातुं शक्यते। किन्तु यदा मनुष्यः वासनामुक्तः भवति तदा तस्य तदेव प्रमाणं वर्तते यत् तस्मात् शरीरात् उत्तमः सुगन्धः आगच्छति। इदमेव प्रकरणं पुनः अग्रे चलति। अग्रे च उक्तं वर्तते, अनात्मवासना जालैस्थिरो भूतात्मवासना नित्यात्मनिष्ठया तेषां नाशे भाति स्वयं स्फुटा। एवं प्रकारेण अनुष्टुप् छन्दसि अयं श्लोकः वर्तते। यत्र भगवत्पादाः किं कथयन्ति तदस्माभिः आदौ पदच्छेदः क्रियते, पश्चात् ज्ञातुम् आयासः क्रियते। अनात्मवासना जालैः तिरोभूत आत्मवासना नित्य आत्मनिष्ठया तेषां नाशे भाति स्वयं स्फुटा इति पदच्छेदः वर्तते। अनात्मवस्तु भवति। अनात्मवस्तु संस्कृतभाषायां वस्तु शब्दः नपुंसकलिङ्गे अस्ति, गुर्जरभाषायां वस्तु शब्दः स्त्रीलिङ्गे अस्ति। तर्हि अत्र वस्तु वस्तूनि वस्तूनि एवं प्रकारेण रूपाणि भवन्ति। वस्तु शब्दस्य विशेषतः 2 अर्थौ भवतः। एकः अर्थः भवति पदार्थः, द्वितीयः अर्थः भवति ब्रह्म। वस्तु शब्दस्य एकः अर्थः भवति ब्रह्म। पूर्वम् अस्माभिः एतस्मिन् विषये चर्चा कृता वर्तते इति कृत्वा अहं तत्र न गच्छामि। अनात्मवस्तु अर्थात् यत्र आत्मतत्त्वं नास्ति, परमार्थता नास्ति, आत्मकल्याणं नास्ति, अनुभूतिः नास्ति, कश्चित् विशिष्टः विशेषः विलक्षणः अनुभवः नास्ति, तादृशः कश्चित् पदार्थः यस्य कामना न कर्तव्या। शाश्वतं सनातनं यदस्ति तस्य एव आराधना कर्तव्या, तस्य एव उपासना कर्तव्या। तेन भवति इदं। तर्हि अनात्मवस्तुनः यदा कामना न क्रियते, कारणम् अनात्मवासना झालैः। अत्र झालैः इति तृतीया बहुवचनं वर्तते। झालेन झालाभ्यां झालैः इति उक्तं वर्तते। तर्हि अत्र भगवत्पादाः कथयन्ति, किं कथयन्ति? अनात्मवासना झालैः। अनात्मवासना झालैः अर्थात् अनात्मवस्तुनः यदा कामना क्रियते, अर्थात् बाह्यजगति विद्यमानानां पदार्थानां यदा यदा कामना क्रियते तदा तदा तिरोभूतात्मवासना, आत्मवासना तिरोभूता भवति। अर्थात् यस्य मनः, यस्य बुद्धिः बाह्यजगति मनः प्रवृत्तमस्ति, बुद्धिः प्रवृत्ता अस्ति, इदमपेक्षते इदमपेक्षते, एतदपि यदि मदीयं भवति वा मम भवति चेत् कीदृशं
बाह्यजगति ये विद्यमानाः पदार्थाः सन्ति तेषु पदार्थेषु यदि प्रीतिः भवति, तेषु पदार्थेषु यदि लोलुपता भवति, तर्हि आत्मनि यः सुगन्धः यः सुवासः परमात्मना स्थापितः वर्तते तिरोभूतः, सः वासः सः सुगन्धः तिरोभूतः भवति, अर्थात् शनैः शनैः तद् नष्टं भवति। तस्यैव शरीरात् दुर्गन्धम् आगच्छति यस्मिन् शरीरे विविधेषु पदार्थेषु रुचिः समुत्पन्ना वर्तते तस्य, अर्थात् विविधान् पदार्थान् यः अभिलषति तस्य शरीरात् दुर्गन्धः आगच्छति। किन्तु बाह्यजगति यस्य प्रवृत्तिः नास्ति, यत्र यस्य स्पृहा नास्ति, यस्य एषणा नास्ति, यस्य काचित् इच्छा नास्ति, उत्तमाः पदार्थाः परमात्मना निर्मिताः सन्ति, किन्तु तेषु सर्वेषु पदार्थेषु मम प्रलोभनं नास्ति, मम लोभवृत्तिः नास्ति, तदानीं सुगन्धः प्रस्फुटितः भवति, नान्यथा तस्य नाशः भवति। न वित्तेषु चित्तं मदीयं कदापि, अत्र जगन्नाथः पंडितराजः जगन्नाथः अस्माभिः स्मर्यते। आधिभौतिकसुखे यस्य प्रीतिः नास्ति, यस्य स्पृहा नास्ति, यस्य इच्छा नास्ति, यस्य एषणा नास्ति, स एव अनुभूतिं कर्तुं शक्नोति यत् तस्य शरीरात् कश्चित् उत्तमः सुगन्धः प्रवहति। तर्हि एतस्य एकः अर्थः भवति, बाह्यजगति स्पृहा न कर्तव्या, आभ्यन्तरजगति स्पृहा कर्तव्या। यथा यथा मनुष्यः बाह्यजगति स्पृहां करोति तथा तथा सः उत्तमः सुगन्धः तिरोहितः भवति, अर्थात् तस्य नाशः भवति, सः आच्छादितः भवति। हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं, सः आच्छादितः भवति। किन्तु यदा मनुष्यः यथा यथा सः मनुष्यः निस्पृहः भवति तथा तथा तस्य शरीरात् उत्तमः सुगन्धः सर्वैः अनुभूयते, न केवलं तेन। चन्दने यः सुगन्धः वर्तते सः सुगन्धः न केवलं चन्दनाय अपि ये केचन चन्दनस्य सम्पर्के आगच्छन्ति ते सर्वेपि सुवासिताः भवन्ति, सुगन्धपूर्णाः भवन्ति। अत्रापि तदुक्तम्। अनात्मवस्तूनि अर्थात् येषां वस्तूनां नाशः निश्चितः अस्ति तेषु पदार्थेषु स्पृहा न कर्तव्या। यदि तत्र स्पृहा भवति चेत् सुगन्धः तिरोहितः भवति, नष्टः भवति, आच्छादितः भवति, अनुभूतिर्न भवति इति उक्तम्। आवृतं करोति, यथा नागमणिः भवति, नागमणिः, तर्हि यावत् कालपर्यन्तं नागः जीवति तावत् कालपर्यन्तं यदि तस्य पार्श्वे मणिः अस्ति चेत् तस्मिन् मणौ बहु विस्तृतः प्रकाशः वर्तते, जाज्वल्यमानः प्रकाशः तस्मिन् मणौ भवति। किन्तु केवलं नागेन स्वशिरः तत्र स्थाप्यते चेत् सम्पूर्णोऽपि प्रकाशः आच्छादितः भवति। केवलं शनैः स्वफणाम् अन्यत्र करोति चेत् तस्मात् मणेः विस्तृतः प्रकाशः सर्वैः अनुभूयते। तद्वत् हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं। बाह्यजगतः वासनया आच्छादितः मनुष्यः भवति चेत् तस्य सुगन्धः अपि आच्छादितः भवति, नान्यथा प्रकाशितः भवति। सर्वेपि अनुभवं कर्तुं शक्नुवन्ति, सर्वेपि अनुभूतिं च कर्तुं शक्नुवन्ति, न केवलम् एकः मनुष्यः। उद्याने यदि पुष्पं विकसितं भवति चेत् तस्य सुवासः सर्वत्र गच्छति, यत्र यत्र वायुः गच्छति तत्र तत्र तस्य सुवासः सुगन्धः वहति। यदि पाकशालायाम् अस्माभिः उत्तमं भोजनं निर्मीयते चेत् तस्य भोजनस्यापि सुगन्धः विविधेषु गृहेषु गच्छति, अस्माभिः अनुभूयते यत् तत्र इदं किमपि निर्मीयते इति प्रतीयते। तर्हि एवं प्रकारेण अनात्मवस्तुषु नाशवन्तपदार्थेषु यदि अस्माकं स्पृहा अस्ति चेत् अस्माकं चेतसि, अस्माकम् आभ्यन्तरजगति, अस्माकम् अन्तःकरणे यः एकः विशिष्टः सुगन्धः परमात्मना स्थापितः वर्तते तस्यानुभवं कर्तुं न शक्यते। नैरन्तर्येण यदि अस्माकं स्थितिः आत्मनि भवति,
अर्थात यदि वयम् आत्मारामाः भवामः, आत्मनि रममाणाः इति आत्मरामाः भवामः, तदानीं ज्ञातुं शक्यते, तदानीं तत् प्रतिभासितं भवति, तदानीं तत् स्पष्टं भवति। अर्थात अनात्मवासनानां झालैः आत्मतत्त्वस्य यः वास्तविकः दिव्यः सुगन्धः अस्ति सः अनात्मवस्तुषु स्पृहया आच्छादितं भवति, आवृतं भवति, आवृतं ज्ञानमेतेन। तद्वत् यथा अस्माकं चेतसि नित्यं विशुद्धं निर्मलं ज्ञानं वर्तते, किन्तु मायया तद् आच्छादितमस्ति। मायायाः आवरणं मध्ये आगच्छति तावत् कालपर्यन्तं तस्य ज्ञानस्य अनुभवः न भवति, यद् ज्ञानं परमात्मना आभ्यन्तरचेतसि स्थापितं वर्तते। किन्तु मायायाः आवरणं गच्छति। यथा आकाशे बहवः मेघाः भवन्ति, ते मेघाः क्रमेण सूर्यम् आच्छादयन्ति। अस्माभिः विचार्यते, ओ सूर्यः गतः, सूर्यस्य प्रकाशः इदानीं नानुभूयते, किन्तु यावत् कालपर्यन्तं मेघाः सन्ति सूर्यस्य अग्रे तावत् कालपर्यन्तं प्रकाशस्य अनुभूतिर्न भवति। किन्तु यदि वायुः प्रवहति एवं च मेघाः व्यपगच्छन्ति चेत् पुनः सूर्यस्य प्रकाशः अस्मासु पतति, एवं च अस्माभिः अनुभूयते यदि इदानीम् अयं सूर्यः स्पष्टतया ज्ञातुं द्रष्टुं च शक्यते। तद्वद् मायायाः आवरणं गच्छति। तद्वद् अनात्मवस्तुषु या अस्माकं स्पृहा वर्तते सा स्पृहा यदि नष्टा भवति चेदपि ज्ञातुं शक्यते यदि इदानीं मम चेतसि यः एकः विलक्षणः सुगन्धः परमात्मना स्थापितः वर्तते तद् मया अनुभूयते। किन्तु अत्र नित्यता नैरन्तर्येण सातत्येन यदि अस्माभिः अभ्यासः क्रियते चेत् एव इदं भवितुमर्हति। तर्हि अनेन झालेन वयम् आच्छादिताः, अनेन जालेन नाम मायाजालेन। अनात्मवस्तुषु अस्माकं स्पृहा वर्तते, तेन अज्ञानेन मायायाः आवरणेन अज्ञानेन मोहेन इदं सर्वम् आच्छादितं वर्तते। किन्तु यदा ज्ञानं प्रकाशितं भवति, अंतःकरणं निर्मलं भवति, शुद्धं भवति, पश्चात् मायायाः आवरणम्, अज्ञानस्य आवरणं, मोहस्य आवरणं स्वतः एव निर्गच्छति। एवं च एकः विशिष्टः प्रकाशः अपि अनुभूयते, एवं च एकः विशिष्टः सुगन्धः अपि अनुभूयते। तर्हि एतत् सर्वं मिलित्वा अर्थात् श्रुतीनां स्मृतीनाम् अभ्यासेन महापुरुषाणां सेवया अस्मासु यद् ज्ञानं स्थितं वर्तते तद् ज्ञानं ते एव प्रकाशितं कर्तुं प्रभवन्ति। अस्माकं सामर्थ्यं नास्ति। ज्ञानं सर्वेषु वर्तते, किन्तु तद् ज्ञानं यदि जागृतं न भवति चेत् तस्य कोऽपि अर्थः नास्ति। यथा रुद्राष्टाध्याय्यां प्रथमे अध्याये नवमे मन्त्रे उक्तं वर्तते, यस्मिन् रेचः सामजजुग्मोखे यस्मिन् प्रतिष्ठिता रथनाभा विवाराः। अर्थात अस्माकं चेतसि चत्वारः वेदाः सन्ति। चतुर्णामपि वेदानां ज्ञानं सर्वेषु मनुष्येषु वर्तते, किन्तु यः कथयति अहं सम्पूर्णं शुक्लयजुर्वेदं जानामि, अर्थात सर्वेपि मन्त्राः उपस्थिताः सन्ति, यदा कदापि यस्य कस्यापि मन्त्रस्य पाठं कर्तुं शक्नोमि, तस्य अर्थः भवति सः मन्त्रः तस्य चेतसि सुप्तः आसीत्, इदानीं जागृतावस्थायां वर्तते इति कृत्वा सः कण्ठस्थः अस्ति इति वक्तुं शक्नोति। अन्येषु सर्वेषु अपि चत्वारः वेदाः सन्ति, एकस्य वेदस्य चर्चा नास्ति, अत्र चतुर्णामपि वेदानां चर्चा वर्तते। चत्वारोऽपि वेदाः तस्य चेतसि सुप्ताः सन्ति, किन्तु यावत् कालपर्यन्तं कश्चित् समर्थः सद्गुरुः, यावत् कालपर्यन्तं कश्चित् गुरुः तत्र तस्य ज्ञाने यद् आवरणम् आगतमस्ति तद् आवरणं न नाशयति, न दूरं करोति, तावत् कालपर्यन्तं तद् ज्ञानं जागृतं न भवति, न जागर्ति। पश्चात् यदा तद् जागृतं भवति अस्माभिः अनुभूयते, ओ एतत् सर्वं तु मयि आसीत्, किन्तु पश्चात् अनुभवः भवति। किन्तु केन भवति?
तर्हि वेदाध्ययनेन इति कृत्वा शास्त्राध्ययनं कर्तव्यमस्ति। कारणं शास्त्रेषु एतादृशाः विविधाः उपायाः निर्दिष्टाः सन्ति यत् त्वयि स्थितं ज्ञानं त्वया यदि अनुभूतं कर्तव्यमस्ति चेत् केन प्रकारेण कर्तुं शक्यते, तदर्थं विविधाः उपायाः सन्ति। अतः स्वाध्यायः कर्तव्यः। उपनिषत्सु इदं वचनम् आगच्छति, स्वाध्यायान्मा प्रमदः, अर्थात् प्रमादः न कर्तव्यः। शास्त्राध्ययने वेदाध्ययने प्रमादः न कर्तव्यः। भवतु अत्र उक्तं शास्त्राध्ययनस्यापि एका वासना वर्तते, किन्तु मया पठनीयमेव अस्ति, मया सर्वं कण्ठस्थीकर्तव्यमस्ति, मया पुनः कुत्रचित् प्रवचने वक्तव्यमस्ति, व्याख्याने प्रतिपादनीयमस्ति, येन मम यशः सर्वासु दिक्षु भविष्यति, सर्वेपि मम प्रशंसां विधास्यन्ति। अनेन भावेन शास्त्राध्ययनं न कर्तव्यम्। पुनरेकवारं कथयामि, यशोलिप्सया शास्त्राध्ययनं न कर्तव्यम्। आत्मज्ञानाय कस्यचित् कल्याणाय शास्त्राध्ययनं कर्तव्यमस्ति। तर्हि अनेन अध्ययनेन एकः उपायः अस्ति वेदाध्ययनं, द्वितीयः उपायः अस्ति शास्त्राभ्यासः, तृतीयः उपायः अस्ति ध्यानं, चतुर्थः उपायः अस्ति समर्पणं, पंचमः उपायः अस्ति निष्कामसेवा, षष्ठः उपायः वर्तते यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। अर्थात् सर्वाण्यपि कर्माणि दिनान्ते अस्माभिः समर्पणीयानि भवन्ति। अस्माभिः इति कृत्वा कर्मकाण्डेपि अन्ते परिसमाप्तिः भवति। तदानीम् अस्माभिः उच्यते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अहं यत्किमपि करोमि, आदिनं यत्किमपि करोमि, किन्तु रात्रौ यदा अस्माकं शयनं भवेत् तत्पूर्वं तत्सर्वमपि समर्पणीयं। नारायणायेति समर्पयामि, सदाशिवायेति समर्पयामि। यत्र यस्मिन् देवे अस्माकं श्रद्धा वर्तते तत्र इदं समर्पणीयम्। अर्थात् समर्पणेनापि इदं भवितुमर्हति। प्रपन्नता आगच्छति चेदपि इदं भवितुमर्हति। अर्जुने सा प्रपन्नता आसीत्। शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् इति अर्जुनेन उक्तं। तर्हि एवं प्रकारेण अत्र उक्तं विविधाः उपायाः सन्ति। भवतु अत्र षड् उपायाः निर्दिष्टाः वा उक्ताः, किन्तु एवं प्रकारेण शास्त्रेषु बहवः उपायाः निर्दिष्टाः सन्ति। सर्वे मनोनिग्रहलक्षणान्ता परो हि योगो मनसः समाधिः। श्रीमद्भागवत महापुराणे 11 स्कन्धे इदं वाक्यम् आगच्छति। यत्किमपि क्रियते, ध्यानं, साधना, उपासना, यज्ञः, दानं, सेवा, त्यागः, तपस्या, व्रतं, यत्किमपि क्रियते, किमर्थं? सर्वे मनोनिग्रहलक्षणान्ता। तर्हि एतैः उपायैः सर्वेपि उपायाः अस्माभिः न कर्तव्याः, किन्तु एकवारं सर्वेपि उपायाः कर्तव्याः, पश्चात् निर्णयः कर्तव्यः। एतेषु सर्वेषु उपायेषु मह्यं कः उपायः वर्तते? विविधाः भक्तयः सन्ति, 9धा भक्तिः वर्तते, किन्तु सर्वाः अपि भक्तयः सर्वेपि कर्तुं न प्रभवन्ति। किन्तु अस्माभिः सर्वाः अपि भक्तयः एकवारं कर्तव्याः, पश्चात् निर्णयः कर्तव्यः। एतासु भक्तिषु मह्यं का एका विशिष्टा भक्ति वर्तते। अहं श्रवणं कर्तुं शक्नोमि, अहं कीर्तनं कर्तुं शक्नोमि, अहं स्मरणं कर्तुं शक्नोमि, अहं पादसेवनं कर्तुं शक्नोमि, अहम् अर्चनं वा पूजनं कर्तुं शक्नोमि, अहं दास्यं सख्यम् आत्मनिवेदनं वा या भक्ति वर्तते, याः भक्तयः सन्ति, तत्र मह्यं का रुचिकरा वर्तते, मम प्रवृत्तिः कस्यां भक्तौ वर्तते, अस्माभिः निर्णयः कर्तव्यः। इति कृत्वा वन्दनभक्तौ अक्रूरः श्रेष्ठः अस्ति, तर्हि तेन अक्रूरेण तथा न विचारितं वन्दनभक्तिस्तु इदानीं मया साधिता, किन्तु स्मरणभक्तिः पुनः मया इदानीं साधनीया वर्तते, साध्या वर्तते, अहं तदर्थं यत्नं करोमि। या एका भक्तिः स्वीकृता सा एव भक्तिः पुनः तेन सर्वेषु कालेषु सा एका एव भक्तिः कृता। अस्माकं मनः तादृशं वर्तते यदद्य श्रवणं बहु कृतम्, इदानीं कीर्तनं करोमि, अद्य कीर्तनमपि जातम्, इदानीं स्मरणं करोमि, स्मरणमपि जातम्, इदानीं पादसेवनं करोमि। तद्वद् अर्चनं, पूजनं, वन्दनं, दास्यं, सख्यम्,
आत्मनिवेदनं याः भक्तयः निर्दिष्टाः सन्ति श्रवणं कीर्तनं विष्णु स्मरणं पादसेवनम् अर्चनं वंदनं दास्यं सख्यम आत्मनिवेदनं सर्वासु भक्तिषु का एका भक्तिः यां भक्तिं सम्यक् प्रकारेण अहं कर्तुं प्रभवामि अस्माभिरेव निर्णयः कर्तव्यः भवति। नवधा भक्ति वर्तते इति न, पण पुनः अग्रे अपि उक्तं वर्तते प्रेमलक्षणा भक्ति वर्तते। तर्हि केवलं भगवता सह प्रेम कर्तव्यमिति न, अपि तु सर्वैः सह। तर्हि एवं प्रकारेण विविधाः उपायाः निर्दिष्टाः सन्ति। तेषु उपायेषु अस्माभिः कश्चिदेकः उपायः अवलम्बनीयः आश्रयणीयः वर्तते। तत्र चत्वारः पुरुषार्थाः अपि सन्ति। अर्थात् एतत् सर्वं मिलित्वा सर्वमपि कृत्वा शास्त्रनिर्दिष्टानुसारेण यत्किमपि क्रियते, यज्ञः क्रियते वा धर्मः क्रियते, सत्कर्म क्रियते, ज्ञानयज्ञः क्रियते, द्रव्ययज्ञः, तपोयज्ञः, योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रता यत्किमपि एतेषु कस्यचिदपि एकस्य उपायस्य आश्रयः क्रियते, पश्चात् अध्यात्मस्य सुगन्धः कीदृशः भवति तद् अनुभवति मनुष्यः, तं सुगन्धम् अनुभवति। तर्हि अध्यात्मस्य अयं सुगन्धः। यथा एकः अगरुधूपः भवति, अगरुधूपः अगरुचन्दनं धूपस्यैव एकः प्रकारः वर्तते, किन्तु अस्माभिः तत्र धूपशब्दस्य प्रयोगः क्रियते, वस्तुतः चन्दनमेव अस्ति। यत्र यत्र सुगन्धः अस्ति तत्र तत्र चन्दनमस्ति वा चन्दनस्य कश्चित् एकः विशिष्टः प्रकारः वर्तते इति अवगन्तव्यम्। अस्माभिः निर्णयः कर्तव्यः परमात्मना यत्किमपि निर्मितं सर्वेषु पदार्थेषु परमात्मना सुगन्धः स्थापितः, किन्तु सर्वेषामपि सुगन्धानां प्रतिनिधित्वं करोति चन्दनम्। यथा परमात्मना विभूतियोगे उक्तं वर्तते गायत्री छन्दसामहं द्वन्द्वसामासिकस्य च अध्यात्मविद्या विद्यानां ऋतूनां कुसुमाकरः मासानां मार्गशीर्षोऽहम्। एवं प्रकारेण यत्र यत्र तस्य प्रतिनिधित्वम् अस्ति तत्तेन परमात्मना उक्तं वर्तते विभूतियोगे। तद्वत् यदि कश्चित् पृच्छति यत् सुगन्धितपदार्थेषु परमात्मा केन रूपेण राजते विराजते चेदस्माभिः अनेन वक्तव्यं भवति, अनेन प्रकरणेन वक्तव्यं भवति यत् सुगन्धितपदार्थेषु अहं चन्दनम् अस्मि इति परमात्मा निगदति वदति। नान्यथा पुष्पेषु अपि सुगन्धः वर्तते, फलेषु अपि सुगन्धः वर्तते, वृक्षेषु पत्रेषु शाखासु सर्वत्र सुगन्धः अस्ति, किन्तु सर्वेषामपि सुगन्धानां राजा वर्तते चन्दनम् इति कृत्वा अत्र चन्दनस्य उल्लेखः कृतः स्यात्। अनेन प्रकारेण पुनः अस्माभिः अवगन्तव्यं भवति यत् अध्यात्मस्य एकः सुवासः भवति, अध्यात्मतत्त्वस्य एकः सुगन्धः भवति। सः सुगन्धः कीदृशः, कदा केन अनुभूतः, तर्हि महापुरुषैः अनुभूतः। पुराकाले वनेषु उपवनेषु स्थित्वा ये ऋषयः मुनयः ध्यानं चक्रुः तैः ऋषिभिः मुनिभिः कदाचित् नद्यां स्नानं कृतं, किन्तु सुगन्धितपदार्थेन स्वशरीरस्य घर्षणं न कृतं, मर्दनं न कृतं, तथापि तेषां शरीरात् अस्माभिः सुगन्धः एव अनुभूयते। कदाचित् स्नानं कृतं चेत् मृत्तिकया स्नानं कृतं, तर्हि मृत्तिकायामपि परमात्मना गन्धगुणस्तु स्थापितः वर्तते। तत्र गन्धवती पृथ्वी, यत्र यत्र गन्धः अस्ति तत्र तत्र पृथ्वी तत्त्वम् अस्ति। तर्हि परमात्मना पृथिव्यां यानि तत्त्वानि स्थापितानि सृष्टानि सर्जितानि तेषु सर्वेषु अपि परमात्मना सुगन्धः स्थापितः वर्तते। कदाचित् कदाचित् अस्माभिः अदृष्ट्वापि वक्तुं शक्यते, सुगन्धेन वक्तुं शक्यते यद् अयं सुगन्धः एतस्य अस्ति, अयं सुगन्धः एतस्य अस्ति। तर्हि किमर्थं वयं वदामः, तत्र तत्र पृथ्वी तत्त्वम् अस्ति, तत्र तत्र गन्धतत्त्वम् अस्ति, घ्राणस्य इदमेव कार्यमस्ति, किन्तु एतादृशः एव एतस्य पदार्थस्य अयं सुगन्धः वस्त्रस्य वर्तते, अयं सुगन्धः पात्रस्य अस्ति, अयं सुगन्धः भोजनस्य अस्ति, अयं सुगन्धः पुष्पस्य अस्ति। एवं प्रकारेण विविधवस्तूनां सुगन्धविषये वक्तुं शक्यते, किन्तु कदापि अस्माभिः तथा उक्तं यद् अयं सुगन्धः मम आत्मनः वर्तते।
तत् शरीरस्य सुगन्धः इत्यस्मिन् विषये न अपि आत्मनः सुगन्धविषये अत्र यद् उक्तमस्ति तस्मिन् विषये प्रोच्यते, कथ्यते, उच्यते, भाष्यते। तर्हि अत्र उक्तं यदा सर्वाः अपि वासनाः पूर्णाः भवन्ति तदानीम् आत्मतत्त्वे यः सुगन्धः वर्तते स्वयमेव प्रकटितः भवति, स्वयमेव उत्पन्नः भवति, आदेशः न देयः भवति। यदा यदा अस्माभिः एतस्य सुगन्धस्य अनुभवः क्रियते, कस्यचित् महापुरुषस्य शरीरात् अस्माभिः ऋषभदेवः तु न विलोकितः। भागवत महापुराणे पंचमस्कन्धे यस्य वर्णनमस्ति सः ऋषभदेवस्तु अस्माभिः नानुभूतः, तस्य सान्निध्यं तु न लब्धं, न प्राप्तं सामीप्यं। किन्तु महापुरुषाणां संगतिः क्रियते तदानीं तत्र विविधानां पुष्पाणामपि सुगन्धः, तत्र पुष्पाणि न भवन्ति, तत्र वनानि न भवन्ति, उपवनानि न भवन्ति, उद्यानानि न भवन्ति। एवं च कश्चित् पुरुषः एकस्मिन् पात्रे पुष्पाणि संस्थाप्य गतवान् अस्ति, एतदपि अस्माभिः नानुभूयते, नावलोक्यते, तथापि तस्मात् स्थानात् उत्तमः सुगन्धः आगच्छति। तस्य कारणं किम्? तस्य महापुरुषस्य उपस्थितिः वर्तते, इदं प्रमाणं। पुनश्च सः महापुरुषः ज्ञानेन जागृतः वर्तते। अयं सुगन्धः तस्य शरीरस्य नास्ति, तस्य ज्ञानस्य अस्ति, तस्य आत्मतत्त्वस्य अस्ति। तर्हि महापुरुषेषु एव सुगन्धः स्थापितः इति न, अस्मासु सर्वेषु तादृशः कश्चित् विलक्षणः सुगन्धः परमात्मना स्थापितः वर्तते। अस्माभिः तस्य अनुभवः कर्तव्यः वर्तते। एतदर्थम् अत्र शास्त्रेषु निर्दिष्टमस्ति। तदानीम् आत्मतत्त्वे यः उत्तमः सुगन्धः परमात्मना स्थापितः वर्तते स्वयमेव प्रभा समुत्पन्ना भवति पश्चात् कालक्रमेण। यथा एका धूपशलाका भवति, धूपशलाका अर्थात् अगरबत्ती, यथा धूपशलाका भवति, यथा धूपः भवति, यथा उद्वर्तनं भवति, यथा पुष्पं भवति, यथा चन्दनं भवति, अस्माकम् अभ्यासः वर्तते। विश्वविद्यालयेषु अस्माभिः अभ्यासक्रमे विविधानां सुगन्धानां कश्चिदेकः अभ्यासक्रमः पठितः नास्ति, तथापि वक्तुं शक्यते यत् अयं सुगन्धः एतस्य अस्ति। किन्तु विविधानां पदार्थानां सुगन्धविषये ज्ञानं वर्तते, किन्तु तादृशः एव कश्चित् विशिष्टः सुगन्धः अस्मासु परमात्मना स्थापितः वर्तते, तस्य सुगन्धस्य ज्ञानं नास्ति। किमर्थं नास्ति? आत्मतत्त्वं शुद्धं नास्ति। किमर्थं नास्ति? बाह्यजगति अस्माकं रुचिः वर्तते, अभिरुचिः अस्ति, तत्रैव अस्माकं दृष्टिः अस्ति, अस्माकं केन्द्रस्थाने अस्माकमेव स्थितिः नास्ति इति कृत्वा सुगन्धस्य अनुभवः न भवति। नान्यथा कश्चित् कथयति भवतां सुगन्धविषये किमपि कथयतु, तस्मिन् विषये अपि वक्तुं शक्यते। तादृशः अपि कश्चित् सुगन्धः भवति किं? प्रश्नः भवति, सर्वादौ भवति, प्रथमः भवति सः सुगन्धः, किन्तु तस्मिन् विषये अस्माभिः नोच्यते, कारणं तत्र अनुभवः नास्ति, अनुभूतिः नास्ति। कदा भवति? केन भवति? तर्हि ध्यानेन, ज्ञानेन, योगेन, साधनया, आराधनया, उपासनया, भक्त्या, सेवया, सत्कर्मणा, विविधैः उपायैः सुगन्धस्य अनुभवं कर्तुं शक्यते इति। अस्तु, कालः सञ्जातः इति कृत्वा अयं विषयः अत्रैव भगवच्चरणयोः समर्प्य द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः परिसमाप्यते। धर्मस्य विजयो भूयात् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।